या देवी सर्वभूतेषु शक्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी मातृरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी निद्रारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी क्षमारूपेण संस्था नमस्तस्यै नमस्तस्यै नमो नमः। या देवी मातृरूपेण संस्था नमस्तस्यै नमस्तस्यै नमो नमः। या देवी अन्नपूर्णेश्वरी नमस्तस्यै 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 नमो नमः। या देवी श्रद्धारूपेण संस्था नमस्तस्यै नमस्तस्यै नमो नमः। या देवी मातृरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी छायारूपेण संस्था नमस्तस्यै नमस्तस्यै नमस्ते। या देवी सर्वभूतेषु छायारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्था नमस्तस्यै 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 नमो नमः।